ॐ श्रीमात्रे नमः श्रीपोलेरम्मा अष्टोत्तरशतनामावळी ॐ श्रीपोलेरम्म नमः ॐ नागेन्द्रपोलेरम्म नमः ॐ सुवर्णादिस्वरूपिण्यै नमः ॐ धनलक्ष्मीपोलेरम्म नमः ओम धान्यं कुरि पिञ्चे पोलारं नमः ॐ महाशक्तिये नमः ॐ सुवर्णादिप्रदात्र्यै नमः ॐ पुत्रपौत्रप्रदायै नमः ॐ दाम्पत्यदायिन्यै नमः ॐ सन्तानलक्ष्मीरूपायै नमः ॐ बुद्धिशुद्धि प्रदात्र्यै नमः ॐ सन्तानवरदायिन्यै नमः ॐ वरसन्तानप्रदाय नमः ॐ शौशील्यगुणवर्धियै नमः ॐ भाग्यभोगविदायिन्यै नमः ॐ सौभाग्यभाग्यदायै नमः विद्यानामकृत्यै शुभायै नमः ॐ विद्यागौरवदायिन्यै नमः ॐ ज्ञानविद्यानुदायिन्यै नमः ॐ भोगविद्याप्रदात्र्यै नमः ॐ महादेव्यै नमः ॐ शुभावहाय नमः ॐ सर्वदिक् पालपूजिताय नमः ॐ वरसौभाग्यदायिन्यै नमः ॐ भक्तरक्षणतत्परायै नमः ॐ सर्वशक्तिस्वरूपायै नमः ॐ सर्वसिद्धिप्रदायिन्यै नमः ॐ सर्वलोकेश्वरेश्वरि नमः ॐ सर्वलोकसमाच्याय नमः ॐ पुण्यरूपिण्यै नमः ॐ ज्ञानविज्ञानजनन्यै नमः ॐ तत्तज्ञानस्वरूपिण्यै नमः ॐ सर्वकल्मषसंहर्त्र्यै नमः ॐ स्मरकोटिसमप्रभायै नमः ॐ पापारण्यधवानलाय नमः ॐ क्षीरब्दितनयाय नमः ॐ संसारदुःखशमन्यै नमः ॐ मधुरस्वरायै नमः ॐ भुक्तिमुक्तिफलप्रदाय नमः ॐ सर्वबन्धविमोक्षिणे नमः ॐ रक्षोविध्वंसकार नमः ॐ गन्धर्वविद्वातत्त्वज्ञाय नमः ॐ चिरञ्जीवीये नमः ॐ पञ्चवक्त्राय नमः ॐ कोटिसूर्यसमप्रभाय नमः ॐ मार्गशिरलक्ष्मीवारमेये नमः ॐ शेषाय नमः ॐ श्रीपोलेरह्मपुत्राय नमः ॐ नागेन्द्रचर्मधराय नमः ॐ नागेन्द्रवलयाय नमः ॐ नागेन्द्रकुण्डलाय नमः ॐ कामरूपिण्यै नमः ॐ कामदायिन्यै नमः ॐ कुलदेवतायै नमः ॐ ताम्बूलकबलोदं चत्कपोलातलशोभिन्यै नमः ॐ श्रीस्वरूपिण्यै नमः ॐ सौभाग्यजातशृङ्गारमध्यमाय नमः ॐ चण्डमुण्डनिशुम्भारिकण्डनायै नमः ॐ देवकन्यायै नमः ॐ शक्तिपूजये नमः ॐ नित्यस्वरूपिण्यै नमः ॐ मधुप्रियायै नमः ॐ कल्याण्यै नमः ॐ सृष्टिरूपायै नमः ॐ अम्भायै नमः ॐ शुभप्रदायै नमः ॐ परमन्त्राय नमः ॐ कालिकायै नमः ॐ मताय नमः ॐ त्रिगुणाय नमः ॐ श्वेताननाय नमः ॐ रूपसौभाग्यदायिन्यै नमः ॐ महानेत्राय नमः ॐ महापुत्रायै नमः ॐ रतिप्रियाय नमः ॐ चन्द्रकोटिशुचिस्मिताय नमः ॐ नागधारिण्यै नमः ॐ कालमृत्युभयङ्कराय नमः ॐ अकालमृत्युसंहरे नमः ॐ भुक्तिमुक्तिप्रदाय नमः ॐ नवनागसमाराध्याय नमः ॐ ह्रीं बीजाक्षरपालाय नमः ओ सर्पमन्त्रस्वरूपाय नमः ॐ सर्वयन्त्रस्वरूपिणे नमः ॐ कुटुम्बवृद्धिदाय नमः ॐ आनन्दरूपिणी नमः ॐ नागराजाय नमः ॐ नागकेशाय नमः ॐ योगक्षेमवहाय नमः ॐ अनाथनाथाय नमः ॐ भविमोचनाय नमः ॐ श्री आभरणाय नागेन्द्राय नमः ॐ इष्टसिद्धिप्रदायकाय नमः ॐ कळाधराय नमः ॐ चन्द्रवर्णाय नमः ॐ सर्वाभरणभूषिताय नमः ॐ ज्वालानेत्रेण नमः ॐ विश्वाम्बायै नमः ॐ ऐश्वर्यासनाय नमः ॐ नागानाथाख्यवर्णिताय नमः ॐ सर्वपापनिवारकाय नमः ॐ ज्योतिर्लिङ्गाध्यक्षाय नमः ॐ सर्वपूजिताय नमः ॐ मोक्षप्रदाय नमः ॐ विश्वरूपाय नमः ॐ कल्पवृक्षस्वरूपाय नमः ॐ ब्रह्मादिदेवनिसुताय नमः ॐ सर्वधर्मस्वरूपिण्यै नमः इति श्री श्रीपूलेरमाष्टोत्तरशतनामावलिः सम्पूर्णम् నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి నా ఛానల్ గ్రోత్కి సపోర్ట్ చేయండి ఓం శ్రీ పోలేరమ్మాయ నమ అని కామెంట్ చేయండి మరిన్ని స్తోత్రాలు అష్టోత్రాలు మంత్రాలు పురాణాల కోసం నా ఛానల్ని వీక్షించగలరు ఓం శ్రీ మాత్రే నమ